श्रीमहामृत्युञ्जयस्तोत्रम्। विनियोगः। ॐ अस्य श्रीमहामृत्युञ्जयस्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः, अनुष्टुप् छन्दः, श्रीमृत्युञ्जयो देवता, गौरी शक्तिः, मम सर्वारिष्टसमस्तमृत्युशान्त्यर्थं सकलैश्वर्यप्राप्त्यर्थं च जपे विनियोगः। ध्यानं। चन्द्रार्काग्निविलोचनं स्मितमुखं पद्मद्वयान्तः स्थितं मुद्रापाशमृगाक्षसूत्रविलसत् पाणिहिमांशुप्रभां कोटेन्दुप्रगलत्सुधाप्लुततनुं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत्। श्रीमहामृत्युञ्जयाय नमः। ध्यानं समर्पयामि। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रभं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थितिविनाशकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतस्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः पीडितं कर्मबन्धनैः तवातस्त्वद्गतप्राणस्त्वच्चित्तोऽहं सदा मृडा इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। शताङ्गायुर्मन्त्रः। ॐ ह्रीं श्रीं ह्रीं ह्रैं ह्र हन हन दह दह पच पच गृहाण गृहाण मारय मारय मर्दय मर्दय महा महाभैरव भैरव रूपेण धनुय धनुय कम्पय कम्पय विघ्नय विघ्नय विश्वेश्वर शोभय शोभय कटु कटु मोहय हुं फट् स्वाहा इति मन्त्रमात्रेण समाभीष्टो भवति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रभं नमामि शिरसा देवं। किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थितिविनाशकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतस्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्युजरारोगैः पीडितं कर्मबन्धनैः तवातस्त्वद्गतप्राणस्त्वच्चित्तोऽहं सदा मृडा इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। शताङ्गायुर्मन्त्रः। ॐ ह्रीं श्रीं ह्रीं ह्रैं ह्र हन हन दह दह पच पच गृहाण गृहाण मारय मारय मर्दय मर्दय महामहाभैरव भैरव रूपेण धनुय धनुय कम्पय कम्पय विघ्नय विघ्नय विश्वेश्वर शोभय शोभय कटु कटु मोहय हुं फट् स्वाहा इति मन्त्रमात्रेण समाभीष्टो भवति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रभं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थितिविनाशकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतस्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं। जन्ममृत्युजरारोगैः पीडितं कर्मबन्धनैः तवातस्त्वद्गतप्राणस्त्वच्चित्तोऽहं सदा मृडा। इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। शताङ्गायुर्मन्त्रः। ॐ ह्रीं श्रीं ह्रीं ह्रैं ह्र हन हन दह दह पच पच गृहाण गृहाण मारय मारय मर्दय मर्दय महा महाभैरव भैरव रूपेण धनुय धनुय कम्पय कम्पय विघ्नय विघ्नय विश्वेश्वर शोभय शोभय कटु कटु मोहय हुं फट् स्वाहा। इति मन्त्रमात्रेण समाभीष्टो भवति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रभं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थितिविनाशकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतस्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः पीडितं कर्मबन्धनैः तवातस्त्वद्गतप्राणस्त्वच्चित्तोऽहं सदा मृडा। इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। शताङ्गायुर्मन्त्रः। ॐ ह्रीं श्रीं ह्रीं ह्रैं ह्र हन हन दह दह पच पच गृहाण गृहाण मारय मारय मर्दय मर्दय महा महाभैरव भैरव रूपेण धनुय धनुय कम्पय कम्पय विघ्नय विघ्नय विश्वेश्वर शोभय शोभय कटु कटु मोहय हुं फट् स्वाहा। इति मन्त्रमात्रेण समाभीष्टो भवति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रभं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थितिविनाशकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतस्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः पीडितं कर्मबन्धनैः तवातस्त्वद्गतप्राणस्त्वच्चित्तोऽहं सदा मृडा इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। शताङ्गायुर्मन्त्रः। ॐ ह्रीं श्रीं ह्रीं ह्रैं ह्र हन हन दह दह पच पच गृहाण गृहाण मारय मारय मर्दय मर्दय महामहाभैरव भैरव रूपेण धनुय धनुय कम्पय कम्पय विघ्नय विघ्नय विश्वेश्वर शोभय शोभय कटु कटु मोहय हुं फट् स्वाहा इति मन्त्रमात्रेण समाभीष्टो भवति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रभं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थितिविनाशकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतस्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः। पीडितं कर्मबन्धनैः। तवातस्त्वद्गतप्राणस्त्वच्चित्तोऽहं सदा मृडा। इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। शताङ्गायुर्मन्त्रः। ॐ ह्रीं श्रीं ह्रीं ह्रैं ह्र हन हन दह दह पच पच गृहाण गृहाण मारय मारय मर्दय मर्दय महा महाभैरव भैरव रूपेण धनुय धनुय कम्पय कम्पय विघ्नय विघ्नय विश्वेश्वर शोभय शोभय कटु कटु मोहय हुं फट् स्वाहा। इति मन्त्रमात्रेण समाभीष्टो भवति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रभं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थितिविनाशकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतस्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः पीडितं कर्मबन्धनैः। तवातस्त्वद्गतप्राणस्त्वच्चित्तोऽहं सदा मृडा। इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। शताङ्गायुर्मन्त्रः। ॐ ह्रीं श्रीं ह्रीं ह्रैं ह्र हन हन दह दह पच पच गृहाण गृहाण मारय मारय मर्दय मर्दय महा महाभैरव भैरव रूपेण धनुय धनुय कम्पय कम्पय विघ्नय विघ्नय विश्वेश्वर शोभय शोभय कटु कटु मोहय हुं फट् स्वाहा। इति मन्त्रमात्रेण समाभीष्टो भवति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रभं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थितिविनाशकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतस्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः पीडितं कर्मबन्धनैः तवातस्त्वद्गतप्राणस्त्वच्चित्तोऽहं सदा मृडा इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। शताङ्गायुर्मन्त्रः। ॐ ह्रीं श्रीं ह्रीं ह्रैं ह्र हन हन दह दह पच पच गृहाण गृहाण मारय मारय मर्दय मर्दय महा महाभैरव भैरव रूपेण धनुय धनुय कम्पय कम्पय विघ्नय विघ्नय विश्वेश्वर शोभय शोभय कटु कटु मोहय हुं फट् स्वाहा इति मन्त्रमात्रेण समाभीष्टो भवति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रभं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थितिविनाशकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतस्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः पीडितं कर्मबन्धनैः। तवातस्त्वद्गतप्राणस्त्वच्चित्तोऽहं सदा मृडा। इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। शताङ्गायुर्मन्त्रः। ॐ ह्रीं श्रीं ह्रीं ह्रैं ह्र हन हन दह दह पच पच गृहाण गृहाण मारय मारय मर्दय मर्दय महामहाभैरव भैरव रूपेण धनुय धनुय कम्पय कम्पय विघ्नय विघ्नय विश्वेश्वर शोभय शोभय कटु कटु मोहय हुं फट् स्वाहा। इति मन्त्रमात्रेण समाभीष्टो भवति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रभं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थितिविनाशकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतस्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः पीडितं कर्मबन्धनैः तवातस्त्वद्गतप्राणस्त्वच्चित्तोऽहं सदा मृडा। इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। शताङ्गायुर्मन्त्रः। ॐ ह्रीं श्रीं ह्रीं ह्रैं ह्र हन हन दह दह पच पच गृहाण गृहाण मारय मारय मर्दय मर्दय महामहाभैरव भैरव रूपेण धनुय धनुय कम्पय कम्पय विघ्नय विघ्नय विश्वेश्वर शोभय शोभय कटु कटु मोहय हुं फट् स्वाहा। इति मन्त्रमात्रेण समाभीष्टो भवति। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रभं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं महादेवं सर्वाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्दं कैवल्यपदगामिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थितिविनाशकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतस्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठे स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगैः पीडितं कर्मबन्धनैः तवातस्त्वद्गतप्राणस्त्वच्चित्तोऽहं सदा मृडा इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। शताङ्गायुर्मन्त्रः। ॐ ह्रीं श्रीं ह्रीं ह्रैं ह्र हन हन दह दह पच पच गृहाण गृहाण मारय मारय मर्दय मर्दय महा महाभैरव भैरव रूपेण धनुय धनुय कम्पय कम्पय विघ्नय विघ्नय विश्वेश्वर शोभय शोभय कटु कटु मोहय हुं फट् स्वाहा इति मन्त्रमात्रेण समाभीष्टो भवति। श्रीमार्कण्डेयपुराणे मार्कण्डेयकृतं महामृत्युञ्जयस्तोत्रं श्रीमहामृत्युञ्जयार्पणमस्तु। ॐ श्रीमहामृत्युञ्जयाय नमः।